श्री स्वामी समर्थ सगळ्यांना आपण ऐकता नवग्रहस्तोत्र चपाकुसुमसङ्काशं काश्यपेयं महतुतिं तमोरिं सर्वपापघ्नं प्रणतोऽस्मि दिवाकरं दधिशङ्कतुषाराम्भं शिरोदारणवसम्भवं नमामि शशिनं सोमं शम्भोमुर्कूटभूषणं धरणी गर्भ संभूतं विद्युत्कांति समप्रभं कुमारं शक्तिहस्तं च मंगलं प्रणमाम्यहं प्रियंगुकलिकाशामं रूपेणा प्रतिमं बुद्धं सौम्यं सौम्यगुणोपेतं तं बुद्धं प्रणमाम्यहं देवानां च च गुरुं काञ्चनसन्निभमा बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवत्कारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजम् छाया मतंडसंभूत तम नमा शने्वर अर्धकार्यम महवीर्म चंद्रादितमर्दनम सिंह का गर्भसंभूत तम राहु प्रणमाम्यहम पलाशपुष्पाशम तारकाग्रहमस्तक रौद्रम रौद्रात्मक घोरम तं के प्रणमाम्यहम इति व्यासमुखोदगीतं यः पठेत् सुसमाहितं दिवा वा यदिवारात्रौ विघ्नशान्तिर्भविष्यति नरनारेन्दृपाणाञ्च भवेद्दुःखस्वप्ननाशनम् ऐश्वर्यमतुलं तेषाम् आरोग्यं पुष्टिवर्धनं ग्रहनक्षत्रजा पीडास्तकराग्निसमुद्रवा ता सर्वा प्रशमं यान्ति व्यासोर्भूतो न संशया इति श्रीव्यासविरचितं नवग्रहस्तोत्रं सम्पूर्णम्